नारायणाय ओम नमो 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 लक्ष्मीनाथसमारम्भा नारयामुनिमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् यो नित्यमच्युतपदाम्भोजयुग्मरुग्म व्यामोहस्तवितराणि मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धो रामानुजस्य शरणं शरणं प्रपद्ये माता पिता यवदयस्तनया विभूतिः सर्वं यदविवर्णयमेन मदन्वयानाम् आज्यस्य वैकुंठ सेनान्यं देवजोतमतीतकं यद्वद्दर्शकरस्पन्दे मध्यमे मध्यस्वरं यस्कर्मग्राध्यापारिशरापजलं विघ्नानिविघ्नन्दिसतं विश्वक्षेण नमास्ते विश्वक्षेणाग्नेत्रस्तादिमहे तन्नो दान्तप्रचोदयात् विश्वक्षेण देवतां ध्यायामि ध्यानमस्मयामि आवाहयामि आवाहनमस्मयामि आवाहयामि आवाहनमस्मयामि रत्नकस्मयामि अखांग पूजां समर्पयामि अष्टोत्तरशतनाम पूजां प्रारंभः అలాగే ఒక పసుపుతోటి ఒక కుంకుమతోటి అలా కొద్దిగా పూజ చేస్తూ ఉండండి ఓం శ్రీ మహాలక్ష్మీ దేవతాం నమః అష్టోత్తర శతనామ పూజాం ప్రారంభః ఓం ఐం హ్రీం శ్రీం ऋकुचे नमः ओम ऐं ह्रीं श्रीं ऋकुचे नमः ओम ऐं ह्रीं श्रीं